క్యాన్సిల్ చేస్తాను. अस्तो वृक्षमावपेन्द्राण भारये नमः श्रीकृष्ण परब्रह्मणे नमो नमः। अद्यमया पूर्वोक्त एवं स्तुवाहनपुत्र पौत्रावृद्ध्यर्थम् उत्तरोत्तराः उन्नतपदवी स्वीकारयोग्यता सिद्ध्यर्थम् उत्तरोत्तराः सकलकार्य दिग्विजयता प्राप्त्यर्थम् ऋतां समेत सोमेश्वर स्वामी देवता प्रीत्यर्थम् आचरित पूर्व संकल्प विधानेन स्वामिनः प्रीत्यर्थम् महाशिवरात्रि महोत्सवाङ्गभूतम् विशेषतः शिवरात्रि प्रयुक्तेन प्रातः उग्राय नमः ओम त्रिलोकेशाय नमः ओम जगन्नाथाय नमः ओम मणीश्वराय नमः ओम सर्वज्ञाय नमः नमः पार्वती पतिये हर हर महादेव। महाकालेश्वराय नमः नमः शिवाय नमः महाकालेश्वराय नमः नमः शिवाय नमः महाकालेश्वराय नमः नमः शिवाय नमः। हर नमः पार्वती पतये। शतमेनमेवाः शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमितिशतं दीर्घमायुः। क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्राणागं शतविषग्वसिष्ठः तौ देवेभ्यः प्रणतो दीर्घमायुः। नवो नवो भवति जायमानोन्नां केतरुषसमेत्यग्रे भागं देवेभ्यो विदधात्यायं प्रचन्द्रमाः सरति दीर्घमायुः। शिवरात्रि शुभाकांक्षलु। బయట నిలబడిపోయినావు చూడనా